अभिवादये अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। लोकसभायाम् अद्य क्रीडासम्बद्धे विधेयकद्वये चर्चा अस्ति प्रस्ताविता। अपरत्र राज्यसभायां समुद्रमार्गतः वस्तुवहनपरस्य विधेयकस्य अभ्युपगमनाय स्यात् प्रशासनस्य प्रयासः। गाजा क्षेत्रे बन्धकानां सहायतार्थं हमास इत्याख्यं संघटनं सन्नद्धम्। परम् इस्रायेलदेशसमक्षं वायवीयाक्रमणवरोधपरः समयः स्थापितः। संयुक्तराष्ट्रसुरक्षापरिषदि बन्धकानां स्थितिमालक्ष्य श्वः विशेषसत्रसमनुष्ठानम्। श्रावणमासिके सोमवासरे अद्य ज्योतिर्लिङ्गेषु अन्येषु शिवमन्दिरेषु च श्रद्धालुसमूहाधिक्यं दृश्यमानम्। हर हर महादेव इत्युद्घोषैः शिवभक्तिमयं जातमस्ति समग्रमपि वातावरणम्। अथ भारत-इंग्लैण्ड-दलयोः मध्ये पञ्चनिकषस्पर्धा समन्वितायाः श्रृङ्खलायाः पञ्चमी निकषस्पर्धा अत्यन्तरोमाञ्चके स्तरे। इंग्लैण्ड-दलं विजयाय इतोपि 35 धावनाङ्कान् अपेक्षते। अपरत्र भारतीयं दलम् अवशिष्टान् क्रीडकान् यथाशक्ति बहिष्कर्तुं श्रृङ्खलां समीकर्तुं च प्रयतेत। साम्प्रतं वार्ताः विस्तृतीकृताः। अद्य संसदः प्रावृट्सत्रस्य तृतीयः सप्ताहः तत्र समारब्धः स्यात्। लोकसभा राज्यसभयोः तावत् अनेकानि महत्त्वपूर्णानि विधायिकार्याणि सूचिबद्धानि सन्ति। एतस्मिन् क्रमे लोकसभायां द्वे विधेयके चर्चार्थम् अभ्युपगमनार्थं च सूचीबद्धे स्तः। अत्र लोकसभायाम् ऐषमः राष्ट्रियखेलशासनविधेयकम् अथ च राष्ट्रियमादकौषधविरोधिसंशोधनविधेयकं चर्चार्थं प्रस्तुते भवेताम्। तत्रैव राज्यसभायाः कार्यसूच्याम् अद्य ऐषमः सागरीयवस्तुवहननामाख्यं विधेयकम् अन्तर्निहितमस्ति। एतेन साकमेव उच्चसदने एतस्मिन् आवश्यकविधायिकार्यैः सह प्रश्नकालावधौ मन्त्रालयैः महत्त्वपूर्णप्रश्नाः अपि उत्थापिताः भवेयुः। गतवर्षे लोकसभानिर्वाचने भ्रष्टाचारः जातः इत्येवं कांग्रेसनेतुः राहुल गान्धेः आरोपः निर्वाचनायोगेन पूर्णतया निराकृतः। एक्स इत्यत्र फैक्ट चेक इत्येतस्य तथ्यपरीक्षणपरस्य लेखनस्य माध्यमेन निर्वाचनायोगः सूचितवान् यत् राहुल गान्धेः वक्तव्यानि भ्रामकाणि निराधाराणि च सन्ति इति। निर्वाचनायोगानुसारेण राहुल गान्धी वारं वारम् आधाररहितान् भ्रमात्मकान् च आरोपान् उपस्थापयति। एतेषु आरोपेषु मतचौर्यसदृशानि अप्रमाणिततथ्यानि अपि सन्निहितानि सन्ति। निर्वाचनतन्त्रे अनुचितरीत्या आपीडवर्धनम् अथ सम्पूर्णे देशे लक्षशः श्रमशीलाः निर्वाचनाधिकारिणः सतर्जनं भयाक्रान्ताः भवेयुः इति तावत् तदीयारोपाणाम् उद्देश्यमात्रम्। ज्ञातव्यमस्ति यत् निर्वाचनायोगपक्षतः एतस्मिन्नेव वर्षे जूनमासिके 12 दिनाङ्के राहुल गान्धेः वार्तालापार्थमपि आमन्त्रितः आसीत्, परन्तु अद्यावधि तत्पक्षतः न किमपि प्रत्युत्तरं प्रतिक्रियामात्रमपि वा आप्तम् इति निर्वाचनायोगः सूचितवान्। रेलमन्त्री अश्विनी वैष्णवः गतदिने गुजरातराज्यस्य भावनगरे अनेकनूतनानां रेलयानानां सप्रवर्तनं हरितध्वजं प्रदर्शितवान्। गुजरात, राजस्थान, मध्यप्रदेशोत्तरप्रदेशराज्यानां मध्ये दीर्घदौर्यक्रमे अपि सम्पर्कसंवर्धनाय हि एतानि रेलयानानि प्रवर्तितानि सन्ति। एतानि नवीनानि रेलयानानि गुजरात, राजस्थान, छत्तीसगढ़, मध्यप्रदेशोत्तरप्रदेश, महाराष्ट्रराज्यानां कृते अतीव लाभप्रदानि सेत्स्यन्ति इति अनुमीयते। बहुत ही गौरव की बात है कि माननीय प्रधानमंत्री श्री नरेंद्र मोदी जी के बहुत बड़े विजन के साथ रेलवे में एक बड़ा परिवर्तन हो रहा है। नई पटरियां बन रही है, नई तरह की ट्रेन्स आ रही हैं। ट्रेन को साफ रखना, स्टेशन को साफ रखना, नए स्टेशन बनाना, कई तरह के काम हाथ में लिए गए हैं। और आज बहुत खुशी की बात है कि भावनगर से अयोध्या धाम को जोड़ने वाली नई ट्रेन आज चालू हुई है। मैं सभी भावनगर के निवासियों को और रास्ते में पड़ने वाले सभी स्टेशनों पे और बड़े शहरों में रहने वाले सभी साथियों का आज अभिनंदन करता हूं। इसी तरह से आज मध्य प्रदेश में 2 गाड़ियां रवाना हुई है।
एक रीवा से पुणे और दूसरी जबलपुर से रायपुर। वहाँ पर भी हमारे सभी यात्रियों को और सभी साथियों को, सभी नागरिकों का मैं बहुत अभिनंदन करता हूँ। उत्तरप्रदेशे ड्रोन इत्याख्यानां यन्त्राणां माध्यमेन भयोत्पादकान् जनान् विरुध्य योगी प्रशासनं कठोरं जातम्। तत्र हि मुख्यमंत्री योगी आदित्यनाथः कथितवान् यदेतान् जनान् आलक्ष्य गैंगस्टर एक्ट इत्याख्याधिनियमः प्रवर्तितः स्यात्। एतेन सहैव आवश्यकतानुगुणं दोषिषु राष्ट्रियसुरक्षाविधिरपि क्रियान्वितः भविष्यति। अत्र क्रमे ड्रोन इत्येतेषां यन्त्राणां दुरुपयोगे अपि कठोरतया कार्याचरणं प्रवर्तितं भविष्यति। प्रदेशे एतस्मिन् प्रमुख गृहसचिवाय अथ आरक्षिमहानिदेशकाय प्रत्येकस्मिन् जनपदे ड्रोन यन्त्रसम्पादितान् घटनाक्रमान् समीक्ष्य कार्याचरणार्थमपि निर्देशः प्रदत्तं गतः। मुख्यमंत्री योगी आदित्यनाथः तावत् सूचितवान् यत् विधिव्यवस्थायाः विपरीतं यदि कश्चिदपि कार्यं विधास्यति तर्हि तं विरुध्य अनुशासनात्मकं कार्याचरणं प्रवर्तितं भवेत् इति। उत्तराखण्डस्थ मदरसाभिधेषु विद्यालयेषु किं वा शिक्षणसम्पूजनसंस्थासु साम्प्रतं संस्कृतश्लोकाः अपि श्रुतिगोचराः भविष्यन्ति। एतदर्थम् उत्तराखण्ड मदरसा बोर्ड इत्येतद् राज्यस्य संस्कृतविभागेन सह सम्बद्धे ज्ञापनपत्रे हस्ताक्षरार्थमपि सज्जम्। मदरसा बोर्ड इत्यस्य अध्यक्षः मुफ्ती शमून कासमी इत्यसौ उक्तवान् यत् संस्कृतभाषा एकेन विशेषधर्मेण एव सम्बद्धा नास्ति। अतः मदरसा बोर्ड इत्येतेन सम्बद्धाः छात्राः यदि अधिगतसंस्कृताः भवेयुः तर्हि अन्येषु अपि क्षेत्रेषु अत्र अधीयानाः छात्राः वृत्त्यवसरान् अवाप्नुयुः। तावत् ध्यातव्यमस्ति यत् उत्तराखण्डराज्यस्य मदरसा बोर्ड इत्येतेन संस्कृताध्यापकान् अवाप्स्यति। एतदर्थं रुड़की कुमाऊं क्षेत्रस्थाः केचन मदरसाभिधाः विद्यालयाः परिचिह्नितपूर्वाः अपि। हमने ये तय किया है कि हम संस्कृत विभाग से आखिरी दर्जे में हमारा चल रहा है कि एमयू करके वो हमें टीचर प्रोवाइड कराएंगे और हम कुछ मदरसों में पहले उसे पढ़ाएंगे। संस्कृत ऐसा नहीं है कि ये किसी विशेष धर्म के लिए है या संस्कृत पढ़ेंगे तो हमारा धर्म परिवर्तन हो जाएगा, ऐसा कुछ नहीं है। बल्कि हमारा ईमान जो है यानी हमारी आस्था है वो और सुदृढ़ होगी और मजबूत होगी। सत्यपि प्रविधिपरे काले आकाशवाणी संचारस्य सुदृढमाध्यमभूता इति निस्संशयं। महाकालस्य नगरे उज्जैने एतस्य वर्षस्य सेप्टेम्बर् मासात् प्रभृति आकाशवाणी केन्द्रस्य समारम्भः स्यात्। प्रसारभारत्याः मुख्यकार्यपालकाधिकारी गौरव द्विवेदी प्रोक्तवान् यत् एतस्य केन्द्रस्य उद्देश्यं स्थानीयेभ्यः किं वा प्रादेशिकेभ्यः कलाकारेभ्यः मञ्चप्रदानम् अथ साधारणजनान् यावत् राष्ट्रियान्ताराष्ट्रियवार्तानां प्रशासनसम्बद्धानां सांस्कृतिकानां च कार्यक्रमादीनामपि प्रापणं स्यात्। उज्जैननगरे एव 28-द्विसहस्रतमाब्दीके सिंहस्थकुम्भसमायोजने कोटिशः श्रद्धालवः आयास्यन्ति। अतः एतदालक्ष्य अपि एतस्य केन्द्रस्य महत्त्वम् अतितरां वर्धेत इत्यपि मुख्यकार्यपालकाधिकारिणा गौरव द्विवेदिना विशिष्य प्रतिपादितम्। हम लोगों का ये प्रयास है कि अगले 3 से 4 सप्ताह में आकाशवाणी उज्जैन केंद्र के नाम से हमारा एक प्रसारण बनकर के तैयार हो जाए। मुझे विश्वास है कि इससे स्थानीय लोगों को अपने क्षेत्र के समाचारों के बारे में, अपने विकास कार्यों के बारे में लगातार जानकारी मिलती रहेगी और जो हमारे उज्जैन क्षेत्र के उभरते हुए कलाकार हैं उनको भी एक मंच मिलेगा जिससे कि वो अपनी कला और प्रतिभा को हमारे श्रोताओं तक ले आकर के सामने रख सकें। सिंहस्थ कुंभ 2028 में जो होगा लगभग इसी समय जुलाई अगस्त के समय में वो आयोजित होगा। लगभग 3 वर्ष का ये समय रहेगा जिसमें कि हम यहाँ की जो तैयारियां हैं उनको बिल्कुल पूरी मुस्तैदी के साथ रेडी कर सकें। जो लोग देश विदेश से आकर के कुंभ में स्नान करना चाहेंगे उनको वहाँ कुंभ के संबंध में होने वाली तैयारियों के बारे में, उनको क्या क्या चीज़ों को देखना है, क्या क्या चीज़ों का ध्यान रखना है, इन सब चीज़ों के बारे में भी हम अद्यतन जानकारियाँ लेकर के उन श्रोताओं के साथ लगातार जुड़े रहेंगे। भारतीय ऋतुविज्ञान विभागः बंगालखात्यां जायमानं संक्षोभम् अवलोक्य सञ्चेतनां प्रसारितवान्। ऋतुविज्ञान विभागानुसारं बंगालखात्याः उत्तरवर्तिभागे निर्मितस्य चक्रवातस्य कारणात् प्रावृट्स्थितिः इतोपि सक्रिया जायते। एतस्मात् राज्यस्य केषुचित् जनपदेषु आगामिनं 6 दिनाङ्कं यावत् अत्यधिकवृष्टेः अनुमानं ऋतुविज्ञान विभागेन विहितम्। तावद्ह्यः प्रभृति दक्षिणवर्तिबंगालस्य उत्तर-दक्षिण-24 परगना जनपदयोः अथ नदिया, हुगली, पूर्व-पश्चिम बर्धमान, बीरभूम, पुरुलिया, बांकुरा इत्यादीनां जनपदानाम् अनेकक्षेत्रेषु सततं वृष्टिः जायते। संयुक्तराज्य अमेरिकादेशस्य राष्ट्रपतेः डोनाल्ड ट्रम्प इत्येतस्य पश्चिमैशियावर्तिक्षेत्रस्य दूतेन स्टीव विट्कॉफ
इत्येतेन तेल अवीव नगरे हमास इत्येतेन बद्धानाम् इस्रायेलदेशस्य बन्धकानां पारिवारिकैः सह मेलनं विहितम्। पीडितानां परिवाराः तावत् बन्धकानाम् एतत् क्षणमुक्त्यर्थं याचनाम् अकुर्वन्। विट्कॉफ इत्येषः पीडितान् आश्वस्तवान् यत् असौ गाज़ाक्षेत्रे सङ्घर्षसमाप्त्यर्थम् इस्रायेल् प्रशासनेन सह योजनानुगुणम् आचरति इति। ध्यातव्यमस्ति यत् 23-अधिक-2000तमाब्दस्य अक्टोबर् मासे हमास इत्येतेन आतङ्किगुल्मेन आक्रमणं कृत्वा प्रायः 250 संख्याकाः इस्रायेलदेशीयाः जनाः बद्धाः आसन्। तेषु बद्धेषु जनेषु समये समये केचन मुक्ताः अपि अभवन्, परन्तु बहवः इस्रायेलदेशीयाः ते अद्यापि हमास संघटनेन बद्धीकृताः एव सन्ति। तावत् गाज़ा क्षेत्रे बन्धकानां सहायतार्थं हमास संघटनं सन्नद्धमस्ति। परम् इस्रायेलदेशसमक्षं वायव्याक्रमणावरोधपरः समयः एतेन आतङ्किगुल्मेन स्थापितः अस्ति। संयुक्तराष्ट्रसुरक्षापरिषदि बन्धकानां स्थितिमालक्ष्य श्वः विशेषसत्रसमायोजनं स्यात् इत्यपि विशिष्टं तथ्यम्। गतमासस्य 30 दिनाङ्के रशियादेशस्य कामचट्का प्रायद्वीपे जातस्य भीषणभूकम्पस्य परिणामाः अनुभूयमानाः सन्ति। तावत् ह्यः पुनरपि अत्रत्यैव कुरीलाख्ये द्वीपे सप्तमिततीव्रतायुतः भूकम्पः अनुभूतिं गतः। अद्यापि एतस्मिन् क्रमे जनधनहानेः तथा सूचना नास्ति। परम् एतस्मिन् क्षेत्रे अधिकतीव्रतायुतात् भूकम्पात् कामचट्का प्रायद्वीपस्थः क्रशेनी निकोव इत्याख्यः ज्वालामुखी सक्रियः जातः अस्ति इति सूच्यते। ध्यातव्यमस्ति यत् एतस्मिन् क्षेत्रे गतमासस्य 30 दिनाङ्कतः 25 संख्याकाः भूकम्पाः अनारतम् अनुभूताः सन्ति। ऐषमः ईश ग्रामोत्सवः सर्वथा भव्यतया आयोजितः स्यात्। आध्यात्मिकगुरुः सद्गुरुः प्रेरणया आरब्धम् आयोजनम् एतत् अधुना 17 संस्करणं स्पृशति। एतदायोजनध्वनि आन्ध्रप्रदेश, कर्णाटक, केरल, तमिलनाडु, तेलङ्गाना, पुदुच्चेर्योडिशानां 35,000-अधिकसंख्याकान् ग्रामान् यावत् प्रतिश्रुतः स्यात्। ग्रामोत्सवरूपे एतस्मिन् महोत्सवे 6,000-तः अधिकानि दलानि 50,000-तः अधिकाः च क्रीडकाः प्रतिभागं करिष्यन्ति, यत्र 5,000-अधिकाः महिलाः अपि सम्मिलिताः भविष्यन्ति इति अवधातव्यतथ्यम्। प्रतियोगितासमायोजनपरः ग्रामोत्सवः एषः सेप्टेम्बर् मासस्य 21 दिनाङ्के कोयम्बटूरस्थे ईशयोगकेन्द्रे आदियोगिसान्निध्ये सम्पन्नः भविष्यति। एतदायोजकाद्यनुसारेण ग्रामोत्सवः एषः ग्रामीणं जीवनम् इतोपि सम्यक् विधातुं सेतुत्वं निर्वहेत्। We conduct volleyball for men, we conduct throw ball for women, there is para volleyball, and then we have the rural games like olden days we used to play those gilli danda, hopscotch, tire race. These kind of rural games we want to try to revive that and bring that to the mainstream. And we also have cultural performances which are being showcased, because a lot of art forms are dying in today's time and age, so we want to showcase that and revive that as well. In short, Gramotsavam is an effort to revive the rural spirit of Bharat, and it is an effort to make everybody playful and joyful. क्रीडावार्तासु भारत इंग्लैंड दलयोः मध्ये पञ्चनिकषस्पर्धा समन्वितायाः श्रृङ्खलायाः पञ्चमी निकषस्पर्धा अत्यन्तरोमाञ्चके स्तरे अस्ति। ह्यः निकषस्पर्धायाः चतुर्थस्य दिवसस्य क्रीडावसानं यावत् इंग्लैंड दलेन 74 धावनाङ्करूपं विजयलक्ष्यम् अनुसरता 6 स्तोभानि पुरस्सरम् 41 धावनाङ्काः अर्जिताः। एवं साम्प्रतमपि विजयार्थम् इंग्लैंड दलाय 35 धावनाङ्काः अभीष्टाः सन्ति। अपरत्र एतस्यां पञ्चम्यां निकषस्पर्धायां भारतीयं दलं विजयाय अपेक्षितं क्रीडकत्रयं बहिष्कर्तुं सर्वथा प्रयतेत। यदि भारतं विजयेत तर्हि पञ्चनिकषस्पर्धा समन्विता श्रृङ्खला परिणामदृष्ट्या समत्वमाप्नुयात्। परम् इंग्लैंड दलं यदि जितं स्यात् तर्हि श्रृङ्खला अपि एषा स्पर्धात्रयजयेन सह एतद्दलं स्वायत्तीकुर्यात्। श्रावणमासस्य अद्य अन्तिमः सोमवासरः अस्ति। तावदद्य प्रातःकालादेव शिवभक्ताः शिवालयेषु पूजार्थम् एकत्रिताः सन्ति। दुग्धजलबिल्वपत्राणि समेत्य भक्तगणाः शिवलिङ्गेषु शिवप्रियवस्तूनि समर्पयन्तः सन्ति। उज्जैननगर्याः महाकालेश्वरमन्दिरे अद्य प्रातःकाले देवाधिदेवस्य पारम्परिकविधिना अभिषेकः जातः। शिवालयेषु रुद्राभिषेकेण सह हर हर महादेव इत्युद्घोषैः समग्रं वातावरणं शिवभक्तिमयं जातमस्ति।
एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।